शासन उपकारक है, अन्यथा प्रमाणित कैसे कर पाएंगे कि ये भट्ट नायक ने कहा है, भट्ट लोल्लट ने कहा है या शंकुक ने कहा है। परिवर्तिनाम आचार्याणाम ग्रंथान अधीत्य एव तर्हि काव्यानुशासनस्य प्रथमा उपादेयता एषा अस्ति यद् एतदाधारेण पूर्वाचार्याणां यानि मतानि यथावत् ज्ञातुं शक्यानि सन्ति। एषा वर्तते प्रथमा उपादेयता। का विशिष्टता काव्यानुशासनस्य? काव्यानुशासने आचार्य हेमचंद्रः काव्यशास्त्रेण सह सम्बन्धान् सर्वान् अपि विषयान् निरूपयितुम् इच्छति स्म। यथा आचार्यः विश्वनाथः साहित्यदर्पणे काव्येन सह नाट्यस्य अपि तत्त्वानां निरूपणम् अकरोत्, तथैव हेमचन्द्राचार्यः अपि अस्मिन् ग्रन्थे सर्वान् अपि विषयान् समावेशयितुम् इच्छति। पुनश्च एषः ग्रन्थः कामपि विशिष्टामपि धरति, यथा विषयाणां निरूपणशैली गद्यात्मिकी सूत्रात्मिकी वर्तते। हेमचन्द्राचार्यः मम्मट इव विश्वनाथ इव च कारिकासु विषयाणां निरूपणं न कृतवान्, तत्र कारिकाः सन्ति, अपि तु विषयप्रतिपादनाय तेन सूत्रशैली गद्यशैली आश्रिता। एषा शैली एव काव्यानुशासनम् अन्येभ्यः ग्रन्थेभ्यः विशिष्टं करोति। कारिकासु कस्यचिदपि विषयस्य निरूपणाय अन्यस्य अन्वयस्य आवश्यकता भवति, मर्यादा भवति। अन्वयस्य बोधः सति एव विषयस्य ज्ञानं भवति। गद्यशैल्यां तथैव न भवति। आचार्यः यद् कथयितुम् इच्छति तत्सर्वं मुक्तमनसा कथयति, अन्वयक्रमेण कथयति, तच्च कथितं सुस्पष्टं भवति। अस्मिन् अनायासे हेमचन्द्राचार्यः सफलः दृश्यते। यदा काव्यानुशासनं पठामः तदा विषयाणां बोधः झटिति भवति इति अस्माकम् अनुभवः। हेमचन्द्राचार्यः विषयाणां निरूपणे सूत्रशैलीम् अवलम्ब्य तस्य अधिकं स्पष्टतार्थं विस्तृतां वृत्तिमपि लिखति। अतः विषयप्रतिपादन दृष्ट्या एषः ग्रन्थः विशिष्टः अस्ति। मित्राणि, अन्ये अपि बहवः विषयाः सन्ति अस्य ग्रन्थस्य वैशिष्ट्यं प्रतिपादयितुं, किन्तु समयाभावेन अहम् अत्र उल्लेखमेव करोमि यद् हेमचन्द्राचार्यस्य काव्यप्रयोजनम् अपि भवन्तः अवलोकयन्तु। तत्रापि वैशिष्ट्यम् अस्ति। हेमचन्द्राचार्येण उक्तं प्रयोजनविषये काव्यम् आनन्दाय यशसे कान्तातुल्योपदेशाय च इति प्रयोजनं। मम्मटाचार्याः अपि तथैव षड्विधं प्रयोजनं प्रोक्तवन्तः, किन्तु किं वैशिष्ट्यम्? अत्र प्रयोजनानाम् अपि एकः अन्वयक्रमः आचार्यैः प्रदत्तः, अतः तद् वर्तते वैशिष्ट्यम्। अत्र आनन्दः, यशः, कान्तातुल्योपदेशः इति त्रयमेव प्रयोजनं तेन उक्तम्। अर्थप्राप्तिः, व्यवहारज्ञानम्, अकल्याणनिवारणम् इति मम्मटोक्तं प्रयोजनत्रयं तेन न उक्तम्। अस्य आशयः अस्ति यद् काव्येन मुख्यतया यद् प्रयोजनं सिद्ध्यति तद् आनन्दः, यशः, मधुरोपदेशः च अस्ति। धनप्राप्तादयः तु गौणप्रयोजनानि सन्ति, अतः तेषां विषये आचार्यः अत्र चिन्तनं न करोति। एतदपि वैशिष्ट्यं वर्तते अस्य प्रयोजनस्य इति अहम् अवश्यमेव अत्र कथयितुम् इच्छामि। पुनः काव्यलक्षणस्य अपि किं वैशिष्ट्यं? तर्हि अत्र तैः यद् काव्यलक्षणं काव्यानुशासने उक्तं तत्र तैः उक्तम् अदोषौ सगुणौ सालङ्कारौ शब्दार्थौ काव्यम् इति। अतः शब्दः अर्थः च मिलित्वा काव्यं कथ्यते। एतौ शब्दार्थौ अदोषौ दोषरहितौ, सगुणौ अर्थात् गुणसहितौ, तथा सालङ्कारौ अर्थात् अलङ्कारसहितौ भवेताम्। अत्र विशिष्टम् एतदस्ति यद् मम्मटाचार्यस्य काव्यलक्षणे अनलङ्कृति पुनः क्वापि इति उक्तवान्। मम्मटस्य मतानुसारं काव्ये अलङ्कारस्य स्थितिः विकल्पात्मिका भवति। अलङ्कारः अस्ति तथापि वरं नास्ति तथापि न हानिः इति मम्मटस्य तात्पर्यं वर्तते। हेमचन्द्राचार्यः काव्यलक्षणे सालङ्कारौ इति उक्त्वा अन्यया रीत्या आत्मनः अलङ्कारवादित्वं स्थापयति इत्यपि वैशिष्ट्यं वर्तते अस्य काव्यलक्षणस्य। रससन्दर्भे अपि किञ्चित् तत्र वक्तुम् इच्छामि। मित्राणि, विभाव अनुभाव व्यभिचारी संयोगाद् रसनिष्पत्ति इति भरतस्य यद् रससूत्रं वर्तते तत्र
भट्टलोल्लटादयः ये च विद्वांसः व्याख्याकाराः सन्ति तेषां स्वीकारः तु अत्र वर्तते, किन्तु सूत्रस्थं यद् संयोगपदं निष्पत्तिपदं च स्वीकृत्य एतानि मतानि प्रवर्तितानि, ये चारों मतों को क्यों प्रवर्तित किया गया? तो इसमें दो शब्द महत्वपूर्ण हैं, एक है संयोग और दूसरा शब्द है निष्पत्ति ही। तो उनके अलग अलग व्याख्याकारों ने अपने मत के अभिप्रेत अलग अलग अर्थ किए हैं, लेकिन हेमचंद्राचार्य ने उसमें परिवर्तन कर दिया। क्या कर दिया? इदानीम आचार्य से हेमचंद्र से रसलक्षणम पुरस्क्रियते। भवन्तः शृण्वन्तु। विभाव अनुभाव व्यभिचारिभिः अभिव्यक्तः स्थायी भावो रसः। भरतमुनेः रससूत्रस्य यद् पदद्वयम् अवलोक्यते ये विवादाः बभूवुः तेषां विवादानां सरलं समाधानम् अस्ति अस्मिन् रसलक्षणे हेमचंद्राचार्यस्य। अस्मिन् रसलक्षणे संयोगपदं दूरीकृतवान्। तत् स्थाने आचार्येण विभाव अनुभाव व्यभिचारिभिः इति तृतीयान्तं यद् पदम् उक्तम्, अर्थात् एतेषां संयोगात् रसनिष्पत्तिः भवति इति विवादमूलं कर्तुर्करणयो तृतीया इति सूत्रं यद् विचिन्त्य आचार्यो हेमचंद्रः एतेषां त्रयाणां कर्तृत्वं करणत्वं वा साधितवान् अस्ति इति मम बुद्धिः। अर्थात् विभावादयः साक्षात् रसम् अभिव्यञ्जन्ति